चतुरुत्तरशततमःसर्गः रावणशूलभङ्गः। तस्य क्रुद्धस्य वदनं दृष्ट्वा रामस्य धीमतः सर्वभूतानि वित्रेसुः प्राकम्पत च मेदिनी। सिंहशार्दूलवान् शैलः सञ्चचालचलद्रुमः बभूव जातिक्षुभितः समुद्रसरितां पतिः। खगाश्च खरनिर्घोषाः गगने परुषा घनाः औत्पातिकानि नर्दन्तः समन्तात् परिचक्रमुः। रामं दृष्ट्वा सुसंक्रुद्धम् उत्पातांश्च सुदारुणान् वित्रेसुः सर्वभूतानि रावणस्याभवद्भयम्। विमानस्तास्तदा देवाः गन्धर्वाश्च महोरगाः ऋषिदानवदैत्याश्च गरुत्मन्तश्च केचराः। ददृशुस्ते महायुद्धं लोकसंवर्तसंस्थितं नानाप्रहरणैर्भीमैः शूरयो संप्रयुध्यतोः। ऊचुः सुरासुराः सर्वे तदा विग्रहमागताः। प्रेक्षमाणा महद्युद्धं वाक्यं भक्त्या प्रहृष्टवत् दशग्रीवं जयेत्याहुः। असुराः समवस्थिताः देवा राममथोचुस्ते त्वं जयेति पुनः पुनः। एतस्मिन्नन्तरे क्रोधात् राघवस्य स रावणः प्रहर्तु कामो दुष्टात्मा स्पृशन् प्रहरणं महत्। वज्रसारं महानादं सर्वशत्रुनिबर्हणं शैलशृङ्गनिभैकूटैः चितं दृष्टिभयावहं। सधूममिव तीक्ष्णाग्रं युगान्ताग्निचयोपमम् अतिरौद्रमनासाध्यं कालेनापि दुरासदम्। त्रासनं सर्वभूतानां दारणं भेदनं तदा प्रदीप्तमिव रोषेण शूलं जग्राह रावणः। तच्छूलं परमक्रुद्धः मध्ये जग्राह वीर्यवान् अनेकैः समरे शूरैः राक्षसैः परिवारितः। समुद्यम्य महाकायः ननादयुधि भैरवं संरक्तनयनो रोषात् स्वसैन्यमभिहर्षयन्। पृथिवीं चान्तरिक्षं च दिशश्च प्रदिशस्तथा प्राकम्पयत्तदा शब्दः राक्षसेन्द्रस्य दारुणः। अतिनादस्य नादेन तेन तस्य दुरात्मनः सर्वभूतानि वित्रेसुः सागरश्च प्रचुच्छुभे। सगृहीत्वा महावीर्यः शूलं तद्रावणो महत् विनद्य सुमहानादं रामं परुषमब्रवीत्। शूलोऽयं वज्रसारस्ते रामरोषान्मयोध्यतः तव भ्रातृसहायस्य सद्य प्राणान् हरिष्यति। रक्षसा मध्यशूराणां निहतानां च मुमुखे त्वां निहत्य रणश्लाघिन् करोमि तरसा समं। तिष्ठेदानीं निहन्मित्वां एष शूलेन राघव एवमुक्त्वा सचिक्षेप तच्छूलं राक्षसाधिपः। तद्रावणकरान्मुक्तं विद्युज्ज्वालासमाकुलम् अष्टघण्टं महानादं वियद्गतमशोभत। तच्छूलं राघवो दृष्ट्वा ज्वलन्तं घोरदर्शनं ससर्ज विशिखान् रामः चापमायम्य वीर्यवान्। आपतन्तं शरौघेण वारयामास राघवः उत्पतन्तं युगान्ताग्निं जलौघैरिव वासवः। निर्ददाह सतान् बाणान् रामकार्मुकनिसृतान् रावणस्य महाशूलः पतङ्गानिव पावकः। तान् दृष्ट्वा भस्मसाद्भूतान् शूलसंस्पर्शचूर्णितान् सायकानन्तरिक्षस्थान् राघवक्रोधमाहरत्। सतां मातलिनानीतां शक्तिं वासवनिर्मितां जग्राह परमक्रुद्धः राघवो रघुनन्दनः।
सातोलिता बलवता शक्तिर्घंटाकृतस्वना नम प्रज्वालयामास युगांतोल्के वसप्रभा साक्षिप्त राक्षसेन्द्रस्य तस्मिन् शूले पपातः भिन्न शक्त्या महान् शूलः निपपातः तद्युतिः निर्विभेद ततो बाणैः हयानस्य महाजवान् रामस्तीक्ष्णैर्महावेगैः वज्रकल्पैश्चितैश्शरैः निर्विभेदो रसिततः रावणं निशितैश्शरैः राघवः परमायत्तः ललाटे पत्रिभिस्त्रिभिः सशरैर्भिन्न सर्वाङ्गः गात्र प्रसृतशोणितः राक्षसेन्द्रः समूहस्तः फुल्लाशोक इवाबभौ स रामबाणैरभिविद्धगात्रः निशाचरेन्द्रक्षतजार्द्रगात्रः जगामखेदं च समाजमध्ये क्रोधं च चक्रे सुभृशं तदानीम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे रावणशूलभङ्गो नाम चतुरुत्तरशततमः सर्गः।